श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ताय भक्ता स्वां परियुपा ये चाप्यक्षरमव्यक्तन् तेषां के योगवित्तमाः श्रीभगवानुवाच मय्यावेश्य मनो ये मान् नित्ययुक्तावुपासते श्रद्धया परयोपेतास्ते मे युक्तातमा यत्त्वक्षरमणिदेश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्चटस्तमचलन् ध्रुवम् सन्नियम्येन्द्रियग्रामन् समबुद्धयः प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता, अव्यक्ता हि गतिर्दुःखन् मयि सन्यस्य मत्पराः अनन्येनैव योगेन मां जायन्तमपासते तेषामहं समुद्धत्ता मृत्युसंसारसागरात् भवामि न चिरात्पादा मय्यावेशितचेतसा शिष्यति मयैव अथवूतन्न संशयाः अथ चित्तं समाधूतन् न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्नुजया अभ्यासेप्यसमर्दोसि मत्कर्मा परमो भव मदत्तमपि कर्माणि कुर्वान् सिद्धिमव्याप्यसि अदैतदप्यशक्नोसि कर्तुं मद्योगमाश्रिता सर्वकर्मफलत्यागन् ततक् गुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यासाज् ज्ञानात् विशिष्यते ज्ञानात् कर्मफलत्याग त्यागच्चान्तिरनन्तरम् अद्वेष्ट सर्वभूतानां मैत्रकरुण एव च निर्ममो निरङ्कारस् समदुःखस् सुखक्षमी सन्तुष्टः सततैयोगी यतात्मा दृढनिचयः मय्यार्पितमनो यो मद्भक्तः समे प्रियः यस्मान्नो द्विजते लोको लोकानो द्विजते च यः अर्शा वेगैर्मुक्तो यस्य च मे प्रियः अनापेक्ष शुशिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोषचि न काङ्क्षती परित्यागी भक्तिमान्यः समे प्रियः समशत्रे च मित्रे च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यानिन्दस्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थितमतिर्भक्तिमान् मे प्रियो नरः के तु धर्म्यामृतमिदै यदोक्तम् पर्युपासते श्रद्धादानमत्परमा भक्तास्तेऽत्रीव मे प्रियः सरस्वदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु